जनकमा पशु मनीषणे जगे कुर्वन्त विदुते सुधीरायत पूर्वं यस्मन्तः प्रजानां तमे मना सुसङ्कल्पमायते सत्य प्रज्ञानमुदतोदिरेतः यज्जयोतिरन्तरमितं प्रजातु यजमानं नानीते किशनकरं क्रियते तन्मा मनः सुकल्पमयायते येन देवं भुवनं भविष्यते प्रतिगृहीतं निमितेन सर्वं जैन यज्ञस्थायते सप्तहोता तन्मे मनः सुखं भवतु दशमिन् नीचः समायदेशे दशमिन् प्रतिष्ठा रतनाभाविवारः यस्य मन्यते सर्वमोक्तं प्रजानां तन्मे मनसिकं भवतु लोकामृदेवाता पुण्यं मनुष्याणां देयते अभिषेकवीर्याजिनः इव बृहस्पतिं यजतिरं सवते तन्मे शिवसङ्कल्पमस्तु हरिओं सहस्रसेविका पुरुषः सहस्राक्ष सहस्रपाचा भूमि सर्वथा अथपतिवायते तिष्ठित साङ्गुलं पुरुखे वेद सर्वे अभिदुतं यद्भाव्यम् उदापेक्षे चाने प्रतिलेनातिरुहते तावानस्य महिमातो गयाया सता पुरुषः पादोवस्य विश्वभूतानि तिर्पास्य अमृतं देहे तिर्पादुधर्व उदयत पुरुष पादोवदया बोधगुणः ततो विश्वङ्गविक्रामत्सा शनांसने अभूततो विराट जायत विराजो वनपुरुषः स जातो वतिरिचयत पदसाभिधूमिमतो पुरा तस्मात् ज्ञातु सर्वभूतं प्रीतं प्रेषिताजं पशुशताचक्रे भयाया नारायण अग्रामे असते ज्ञात सर्वभूत संप्रीतं प्रेषिताजं पशुशताचक्रे भयाया नारायण अग्राम सते तस्मात् ज्ञात सर्वभूतरीचः समाने जगीरे सन्नासे जगीरे तस्मात् तस्मात् जायत तस्मात् सवा अजायन्ते केतु व्यादतः गावो हजगीरे तस्मात् समाजाता अजाव यज्ञेवरहिते परोक्षं पुरुषं जातमग्रतः तेन देवाजन्त साधया ऋषि यत् पुरुषं वैदधो कथितो वैकल्प्य मुखं किं सातित् किं बाहु किं रोपदाहु जयते ब्राह्मणो वच मुखमानयत् बाहु राजन्यः किता पुरुषदर्शनाय दर्शयापदभ्यां चतुर्हो अजायत चंद्रमा मनसो जात चक्षु सूर्यो अजायत सोतात् गायो च प्राणश्च मुखात् अग्निरजायत नाभ्यायासीत् अन्तरिक्षं शिशोदधमोन् तत्पदभ्यां भूमिरधिष श्रोत्रात् तदा लोकाय कल्पय नियतपुरुषेण हविषा देवा यज्ञमतन्मत वसन्तो स्यादिराजं गेसेदं शरदे सप्तशयातन परिधाय इति सप्त समिदकिता तेन देवा जगं सर्वानां धनपूर्वं पदं जैन जगमय देवाचानि धर्माणि पद्मानि आस ते अनाकं महिमाना सचन्ते यत् पूर्वे साध्याय सन्ति देवा अद्वया समेते वैदेवे राजा च विश्वकर्मणः समस्तेत्रागे तस्य त्वष्टाभिद ध्रुवमेते धर्मतस्य देवस्य मदान मदगे वेदामेतं पुरुषं धन्यमान्ते मादित्यवरणं तमसः पश्चात् तमेव विद्वा ते मृत्युमेति नायन पाठाभ्यस्य अन्येन प्रजापति सदते गर्भे यन्त्रे जायमानो बहुधा विजायते तस्य योनि पदपश्यन्ते धीरा तस्मै नातस्तोर्भुनानि विश्वा ये देवयातपतियो देवानां पुरोहितः पूर्वो यो देवभ्यो जातो नमः ब्राह्मणे रोषं ब्रह्मा जयन्ते देवाय अग्रे तत्र ब्राह्मणो विदात तस्य देवा अश्वसे
श्रीचक्यते लक्ष्मी च पत्ना अहोरात्रे पार्श्वे नक्षत्राणि रूपमं विष्णुभ्या तम् ईश्वराणि शरणामुं वैश्वराण सर्वलोकम् ईश्वराण हरि ओम द्वितीय अध्यायः हरि ओम आशोषि शानो भीष्मो न भीमो घना घनः यो गणचर्च श्रेणी नमो संकटनिमिषाये कवीरा सत्ता सेना अजयत सामेदं संकृतेन निमिश्रेण जुजुडा यत् कारणेन दुष्चोऽनेन धीषुरान त्रिदिनेन जयत तथा सौदामयोगो नरयुगो हस्तेन भीषणः सायुषो हस्तेन निसंगजीभेदवशेषा अस्पाष्टा सायुधो इन्द्रो न गणने सात्रेष्टगेत सोमपाबाहो शरदायुङ्गत्वा पतेताभिरष्टा बृहस्पते परिदेयारथेन रक्षोहाय मित्राणा अबधाम्यमाना प्रभो जयन्ते सेना प्रमीणो दोदा जय अस्माकमेते पितारथानां बल विज्ञाय हस्तवीरः प्रवीरः सस्वान वाजे समान उग्रो अभिवीरो अभीष्टवासोऽजातमित्रं रथम् अतिथि गोविदा गोत्रविन्द गोविन्द वज्रबाहु जते मन्ये प्रणयिमिनं तमोजसा सन्निमं सजाताय नो वीरध्वमिन्द्र सखायो मनुसरं वदवम् अभिगोत्राणि सता गायमानोद्यो विरासतमयून् रीनन्द्रः दुष्णवनः पितृनसाङ्गजेयो अस्माकं सेनायावतो प्रतयो तसो निद्रयासो निताभिरसपदेरदक्षिणा जागा एतो संदेव सेनानाभिमदेशां जते भक्तमेहतग्रमेन्द्रस्य वरुणवरुणस्य रागः आदित्यानां मरुतः गन्धः उग्रमः महामनुषां गोचवनां घोषं देवानां जयतामुदयष्टामुददर्शा मध्यवायुनन्दनूत सद्वनां मामकानां मनामसे मुद्गुत्रहन्वाजिनां वाजिनेत्र तनां जयन्तामयान्दोदुदाः अस्माकं मित्रं यशमेते सुभवते अस्माकम् इलायुषता जयन्त अस्माकं विरायुतरे भवन्तो समा उदये अवताहमिषो अमीशं चेतं प्रदे लोभयन्ते गृहणान् पदे परे अने प्रेमिनिर्दयाव्यातदुआ चौकरेण देनां मित्रे हस्ते मदा ससन्ताम् अवशिष्टा परापत सरपय ब्रह्म शासीते गता मित्रनां पदयस्त्व आमेषां कञ्चनिनो हितं तेता जायता न इन्द्रो शर्मा यच्छतु